स्थापयन्ति आशासुराशी भवदङ्गवन्दे भासैरदाचीकृतदुःखीः मन्दस्मितैर्निन्दितशारदेन्दुं वन्दे रवीन्द्रासनसुन्दरोत्तमाम् श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करम् सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम् अरविन्दासनसुन्दरी भगवती शारदां भक्त्या प्रणम्य शङ्करभगवत्पादान् सप्रश्रयम् अभिवन्द्य तत्र भवतां श्री श्री भारतीतीर्थस्वामिपादानां पदपङ्केरुहयोः नतिततीः भक्त्या समर्प्य सद्यस्वीकृतसन्न्यासानां परमपूज्यानां विधुशेखर भारती महास्वामिनां चरणकमलयोरपि नतिततीः समर्प्य विदुषां भवतां समेषां पुरस्तात् कतिचन एव वचनकुसुमानि सुरभारत्या उपहारीकर्तुं प्रयतते अयं जनः। अस्मिन् सुमहति महति भागग्रहणेन अहम् आत्मानं धन्यं मन्ये। अस्मिन् महोत्सवे समुपस्थिताः ज्येष्ठाः श्रेष्ठाः वरिष्ठाः विद्वांसः तथैव अस्याः संस्कृतमहापाठशालायाः भूतपूर्वाः अधुनातनाश्च भाग्यवन्तश्छात्राः एतान् सर्वान् छात्रान् उद्दिश्य मया भाग्यवन्तः छात्राः इति शब्दस्य प्रयोगः बुद्ध्या क्रियते। किमर्थम् एते छात्राः भाग्यवन्तः अन्ये न इति चेत् अस्याः सुमहत्याः पाठशालायाः अतिप्राचीनायाः पाठशालायाः यस्याः पाठशालायाः आरम्भः 20-अधिक-100 प्राक् प्रवृत्ता तस्याः पाठशालायाः संस्थापनस्य उद्देशः कः अस्ति नाम एव स्पष्टतया निरूपयति। इयमस्ति सद्विद्या संजीविनी संस्कृत पाठशाला। यद्यपि गुरुभिः व्याख्यातव्येन तथापि अस्मिन् नाम्नि संजीविनी पदं यदस्ति तस्य पठनेन बहवः विचाराः स्मृतिपथम् आयान्ति। संजीविन्याः प्रयोगः किमर्थं क्रियते इति चेत् मूर्छितानां पुनर्जागरणाय संजीविन्याः प्रयोगः क्रियते। भगवता वाल्मीकिना श्रीमद्रामायणे युद्धकाण्डे हनुमान् संजीविनी आनीतवान् इति कथा निरूपिता अस्ति। आदौ शक्रजितः बाणप्रयोगेन समग्रमपि वानरसैन्यं रामः लक्ष्मणश्चापि यदा मूर्छिताः भवन्ति तदा विभीषणः प्रथमम् आगत्य कांश्चित्
कांश्चित् कपिवीरान् उत्थाप्य अन्येषाम् अन्वेषणं कर्तुं गच्छति। आदौ हनुमता सह गच्छति सः, अग्रे गमनेन जाम्बवन्तं पश्यति। बाणग्रस्तः जाम्बवान् यद्यपि मूर्छितः न, तथापि सः द्रष्टुं न शक्नोति, तादृश्यां स्थितौ भवति जाम्बवान्। यदा समीपं गच्छति जाम्बवान् विभीषणम् अभियानं केन प्रकारेण इति चेत् कण्ठस्वरं श्रुत्वा भवान् विभीषणः इति अहम् अवगतवान् इत्युक्त्वा झटिति सः पृच्छति, सः मारुतिः कुशली अस्ति किम् इति पृच्छति। विभीषणः आश्चर्येण पृच्छति, रामः अपि कुशली इति त्वया प्रश्नः न कृतः, लक्ष्मणः कुशली इति प्रश्नः न कृतः, अङ्गदः कुशली इति प्रश्नः न कृतः, किमर्थं हनुमान् कुशली वा इति प्रश्नः कृतः। तदा जाम्बवान् वदति, तस्मिन् हनुमति जीवति, अन्ये सर्वेपि जीवन्ति। एवमुक्त्वा ततः जाम्बवान् प्राप्तचेतनः हनुमन्तम् आदिशति, एतेषां सर्वेषामपि पुनरुत्थापनाय, पुनः प्रबोधनाय सञ्जीविन्याः आनयनं कर्तव्यं। हिमालयं गत्वा ओषधिपर्वतं प्राप्य ततः ओषधिविशेषान् आनयति। तदा हनुमान् गत्वा आनयति। महती कथा अस्ति। तस्य सञ्जीवनौषधस्य घ्राणमात्रेण सर्वेपि वीराः पुनरपि प्रबोधिताः अभवन्। पुनरपि यदा रावणास्त्रप्रयोगेण लक्ष्मणः मूर्छितः आसीत्, तदानीमपि पुनः तामेव प्रक्रियाम् अनुवर्तयति हनुमान् सुषेणस्य आज्ञाम् अनुसृत्य। तात्पर्यं तु इदमस्ति, सञ्जीविन्याः प्रयोगः कुत्र क्रियते लोके इति चेत् यत्र मूर्छा सम्प्राप्ता अस्ति तदा ततः पुनर्जागरणाय सञ्जीविन्याः उपयोगः क्रियते। लोकः तदा तदा मूर्छितः। मूर्छावस्थायाः एकं लक्षणं सत्यम् असत्यम् इत्यस्य अवगमनं न भवति। असति सदिति कल्पना कदाचित् क्रियेत मूर्छावस्थायां, तदा तेषां प्रबोधनार्थं सञ्जीविन्याः उपयोगः क्रियते। अत एव महामहोपाध्यायः कोलाचलमल्लिनाथसूरिः स्वस्य रघुवंशटीकायाः नाम करोति सञ्जीविनी व्याख्याय। सः लिखति, भारती कालिदासस्य दुर्व्याख्या विषमूर्छिता। कालिदासस्य वाणी इदानीं लोके अन्यान्यविदुषां कारणतः दुर्व्याख्यानां कारणतः विषमूर्छिता अस्ति। अतः कालिदासस्य वचनानां वास्तविकः अर्थः कः इति अनन्तरकालिकाः अवगन्तुं न शक्नुमः। वस्तुतः कालिदासस्य गिरां सारं मातृशाः अवगन्तुं न शक्नुवन्ति इति स्वयं मल्लिनाथः लिखति। कालिदासगिरां सारं कालिदाससरस्वती चतुर्मुखो तवा साक्षात् विदुर्नान्ये तु मादृशाः इति लिखति स्वयं मल्लिनाथः। सः मल्लिनाथः चिन्तयति, बहवः जनाः स्वीयां व्याख्यां योजयन्तः कालिदासस्य वचनानाम् अर्थम् अन्यथा कृतवन्तः। अतः कालिदासस्य वचनानां समीचीनम् अर्थं ज्ञापयितुमेव इयं सञ्जीविनी व्याख्या मया क्रियते इति सङ्कल्पं कृतवान् आरभ्य। अधुना अतः एव कालिदासस्य ग्रन्थस्थवाक्यानां समीचीनम् अर्थं मल्लिनाथस्य कारणादेव वयं वक्तुं शक्नुमः।
अतः कदाचित् भासते कालिदासगिरां सारं कालिदासः सरस्वती यदस्ति यतः कालिदासः स्वयमेव लिखितवान् सः यदि न जानीयात् अतः कालिदासः तादृशां वचनानां प्रयोगं न कुर्यात् अतः कालिदासः जानात्येव अतः तत्र पुनरुक्तिं परिहृत्य कालिदासगिरां सारं मल्लिनाथः सरस्वती इति यदि वदेम दोषः न स्यात्। तथा कालिदासस्य गिरां सारं सम्यक् सङ्गृह्य सः अस्मभ्यं दत्तवान्। इत्थञ्च सञ्जीविन्याः प्रयोगः सम्मूर्छितानां पुनः प्रबोधनाय। मूर्छावस्था कीदृशी इति चेत् समाजे कश्चन सम्मोहः व्याप्तः भवति। सः समाजः साधु किम् असाधु किम् इति अवगन्तुं न शक्नोति। विद्यायाः विषये गुरुचरणैः अधुनैव स्मारितं विद्यया विन्दते अमृतम् इति। सा विद्या या विमुक्तये इति अस्माकं देशे ऋषयः बहु पूर्वमेव अवदन्, किन्तु गच्छता कालेन तदस्माकं जनानां विस्मृतिपथं गतमासीत्। तस्मात् कारणात् यदि कश्चन वास्तविकी इमां विद्याम् अभ्यसितुं प्रयतते तर्हि तत्र उत्साहभञ्जनरूपं कार्यमपि क्रियमाणमासीत्। स्वस्य जीवनादेव किञ्चन उदाहरणम् अहं प्रस्तोतुमिच्छामि। प्रायः 50 वर्षेभ्यः प्राक्तनी कथा एषा। तदा अहम् अत्यन्तं लघुः बालकः आसम्। अस्माकं कुटुम्बे कदाचित् कश्चन विचारः प्रवृत्तः इति अनन्तरकाले मया श्रुतम्। अयं बालः गुरुकुलं गत्वा संस्कृतं पठतु केनचित् अभिप्रायः प्रकाशितः आसीत्। किन्तु अद्यैव गृहजनैः चिन्तनं कृतं गुरुकुलं गत्वा पठनम् इदं साधारणं न, तत्रैव वासः करणीयः, तदा तदा गृहं प्रति आगन्तुं नैव शक्यं, तथैव युतकं धर्तुं न शक्यं, तथैव शिखापि दर्तव्या। अतः एतस्मात् कारणात् मास्तु तत् शिक्षणम् इति चिन्तनं कृतमासीत्। नाम यद् उत्तममस्ति तदर्थं यद् अनुसर्तव्यमस्ति तद् करणीयमेव इति अस्माकं समाजे बहुत्र सा भावना एव नास्ति। मोहः प्राप्तः अस्ति। पुनरपि एकं प्रसङ्गम् अहं स्मर्तुम् इच्छामि। ततः 10 वर्षाणाम् अनन्तरं कर्मसंयोगवशात् इति यथा वदामः, मया पुनः संस्कृतमेव पठनीयम् आपतितम्। अत्र पठितुम् अवसरः मया न प्राप्तः। रजतपीठपुरं गतवता मया तत्रत्य पाठशालायां संस्कृताध्ययनमेव आरब्धमासीत्। ततः वर्षानन्तरं मया स्वग्रामं प्रति आगतम्। इतः समीपे एव मम ग्रामः अस्ति। ग्रामम् आगच्छता मया मध्ये मार्गं शृङ्गगिरौ अवतीर्य भगवत्याः शारदायाः दर्शनं कृतम्। परमपूज्याः तदानीन्तनाः स्वाचरणाः श्रीमदभिनव विद्यातीर्थस्वामिनः तदा अत्र अध्यक्षाः आसन्, पीठाध्यक्षाः। तेषां दर्शनं कर्तुं मया गतम्। उडुपि संस्कृतमहापाठशालातः अहम् आगतः आसम्। प्याण्ट् इति यदुच्यते ऊरुकं तद् धृत्वा आगतवान् आसम्। युतकम् अन्तर्युतकं च निष्कास्य हस्तेन धृत्वा अन्यैः सर्वैः सह मया गतम्। नृसिंहवने गुरूणाम् आवासं गत्वा गुरूणां दर्शनं कृतं, प्रणामः कृतः। अत्यन्तं सहजतया गुरवः प्रश्नं कृतवन्तः। कन्नडभाषया आसीत् तद् प्रश्नोत्तरम्।
किं ते नाम इति ते अपृच्छन् विश्वासः इति अवदत् किं करोषि इति अपृच्छन् अहं संस्कृतं पठामि इति उक्तवान् झटिति स्वामिपादानां मुखारविन्दात् इदं वाक्यं निर्गतमासीत् 50 वर्षाणाम् अनन्तरमपि स्मरामि 45 ವರ್ಷಾಣಾನಂತರಮಪಿ ಏನಯ್ಯ ಸಂಸ್ಕೃತ ಓದ್ತಾ ಇದ್ದೀನಿ ಹೇಳ್ತಾ ಇದ್ದೀನಿ ಮತ್ತಿದೇನು ನಿನ್ನ ಅವತಾರ ಗುರುವಿಃ ಏವಂ ಉಕ್ತಮಾಸಿ नाम उत्तमं किं सात्विकं किं तस्य अवगमने अस्माकं सामर्थ्यं लुप्तमस्ति इयमेव उच्यते कुत्र कथं गन्तव्यं सोऽयं कालिदासः अभिज्ञानशाकुन्तले ऋष्याश्रमं प्रति प्रवेशसमये विनीतवेषेण प्रवेष्टव्यानि तपोवनानि नाम इति वदति एवं जीवने कुत्र कथं व्यवहर्तव्यम् इति शिक्षणमपि संस्कृतशिक्षणं ददाति अतः वस्तुतः शिक्षणं नाम संस्कृतशिक्षणमेव तद्विद्यानां या आध्यात्मिकी विद्या अस्ति एषा एव सद्विद्या अस्ति तस्याः सद्विद्यायाः पुनर्जागरणाय पुनः प्रबोधनाय समाजे यः मोहः व्याप्तः आसीत् तस्य दूरीकरणाय पुनरपि वेदविद्यायां सर्वेषां जनानाम् आसक्तिः निर्मिता यथा भवेत् तथा करणीयमिति धिया एव सच्चिदानन्द शिवाभिनव नरसिंहभारती महास्वामिभिः इयं पाठशाला संस्थापिता आसीत् इति श्रूयते तस्यां पाठशालायां अध्ययनं कृतवन्तः ये इदानीं कुर्वन्तश्च सन्ति यदि ते भाग्यवन्तः न स्युः तर्हि के वा भाग्यवन्तः स्युः अत एव मया तस्य पदस्य प्रयोगः कृतः अस्ति भाग्यवन्तः छात्राः इति तादृश्याम् अस्यां पाठशालायां 5 वर्षाणि वा 7 वर्षाणि वा कदाचित् 12 वर्षाणि वा स्थित्वा वयमत्र अध्ययनं कुर्यामः कथम् अध्ययनं करणीयं छात्रविषये द्वित्राणि वचनानि केवलं वदामि कालिदासः रघुवंशे पुनः दिलीपम् आदिशति नन्दिनी भेद्वाः समाराधनं भवता कर्तव्यम् नन्दिन्याः उपासना कर्तव्या कथमिति चेत् विद्याम् अभ्यसनेनैव प्रसादयितुमर्हसि तस्मिन् समये वसिष्ठमहर्षिः स्मारयति यथा अभ्यसनेन विद्यां कश्चन जनः प्रसादयितुम् अर्हति तथैव भवता नन्दिनी प्रसादयितव्या विद्यायाः प्रसादनं न स्वीकरणं प्रतिदिनं प्रतिक्षणं तस्याः प्रसादनार्थम् अस्माभिः प्रयत्नः करणीयः नन्दिनी यदा तिष्ठति भवान् अपि तिष्ठतु यदा उपविशति तदा उपविशति भवान् अपि उपविशतु सा यदा जलं पिबति तदा जलं सेवताम् इत्यादि भिन्नभिन्नप्रकारेण आप्रसादादस्यास्त्वं परिचर्यापरो भव इत्यादिकमुक्त्वा सः अनन्तरं तत् प्रेषयति अग्रिमां कथां वयं जानीमः अनेन प्रकारेण विद्यायाः सङ्ग्रहणार्थं कश्चन अवसरः अस्माभिः प्राप्तः अस्ति ये इदानीम् अत्र पठन्तः सन्ति तैः छात्रैः छात्रशब्दस्य विषये यदा उच्यते मया किञ्चित् स्मर्यते सिद्धान्तकौमुद्यां तु छादयति गुरुदोषान् इति छात्रः इति निष्पत्तिः प्रदर्शिता अस्ति गुरौ अस्माकं गुरौ यः अस्माकं शिक्षणं दत्तवान् तस्मिन् गुरौ कदाचित् केऽपि दोषाः स्युः नाम तेषां विषये अस्माभिः प्रच्छादनं कर्तव्यं गुरुदोषाः छादनीयाः एवं यः करोति सः छात्रः अहं तदा तदा विनोदार्थं वदामि अधुनातनछात्राः अपि छत्रधारिणः
तेपि किमपि विशिष्टं छत्रं गृहीतवन्तः भवन्ति। तादृशं छत्रं गृहीतवन्तः भवन्ति अधुनातनाः छात्राः। 5 वर्षाणामनन्तरं 6 वर्षाणामनन्तरमपि गुरोः सद्गुणाः शिष्ये सङ्क्रान्ताः एव न भवन्ति। यतः मध्ये तादृशं छत्रं गृहीतवन्तः। अतः एव अस्माकम् इदानीन्तनशिक्षणे ज्ञानस्य ह्रासः दृश्यते। सकृत् कल्पनां कुर्मः। अस्माकं गुरोः यदि ज्ञानमासीत् तत्र 6ांशो वा अस्मासु वर्तते किम् ह्रासः जायमानः। तस्य वर्धनं यथा भवेत्, अस्माकं गुरोः ज्ञानस्य सम्यक् ग्रहणस्य अस्माकं प्रयत्नः यथा भवेत्, तथा इदानीन्तनाः वयं सर्वेपि प्रयत्नं कुर्मः इति निवेदनं करोमि। ते वयं सर्वेपि केषां निकटे स्मः इदानीं? करुणावरुणालयानां भारतीतीर्थस्वामिपादानां पदकमलयोः सन्निधाने समीपे वयम् अस्माकं जीवनं सार्थकं कुर्वन्तः स्मः अत्र निवसन्तः। तेषां विषये नाधिकं कथयामि। कदाचित् अस्मद्गुरुजनैः महाबलेश्वरभट्टपादैः वैयाकरणैः अस्मदीये सम्भाषणसन्देशे किञ्चन लेखनं लिखितमासीत्। विग्रहवान् धर्मः इति तस्य शीर्षकमासीत्। भगवान् वाल्मीकिः श्रीमद्रामायणे रामचन्द्रस्य विषये लिखन् एतां पङ्क्तिं लिखति, रामो विग्रहवान् धर्मः। तदेव पुनः लिखन्तः भट्टपादाः लिखन्ति, विग्रहवान् धर्मः इत्येव अस्मद्गुरुणा विषये वक्तुं शक्यम्। अस्मिन् विषये यदि मया वाक्यद्वयं योजयितुं शक्यं, विग्रहवान् धर्मः इति, विग्रहवत् शास्त्रमिति, विग्रहवती अध्यात्मविद्या इति वा येषां विषये कथयितुं शक्यं, तेषां श्री भारतीतीर्थस्वामिपादानां चरणारविन्दयोः समीपे अधीयानाः छात्राः वयं सर्वेपि तस्मात् कारणादेव प्रतिदिनं येधमाना वर्धमाना, तस्मात् कारणादेव मोदमानाश्च संस्कृतं पठामः। संस्कृतपठनेन अस्माकं विकासः भवति। संस्कृतभारती कारणतः वयम् इदानीं समाजे सर्वत्र संस्कृतस्य नयनं कर्तुं प्रयत्नं कुर्वन्तः स्मः। अस्माकम् अनुभवः, बहवः संस्कृतं पठितुं येषु दिनेषु अग्रे आगच्छन्तः सन्ति। अस्माकं समीपे अमूल्यः कश्चन निधिः अस्ति, किन्तु सः निधिः केवलं रक्षणेन न वर्धते। तस्य निधेः वितरणं कर्तव्यम् अस्माभिरस्ति। सर्वत्र तस्य वितरणं करणीयमस्ति। संस्कृतविद्यायाः प्रसारः अस्माभिः करणीयः अस्ति। एतदपि अस्माकम् उत्तरदायित्वमस्ति। अतः वयं वास्तविक अर्थेन अध्यात्मविद्यायाः संस्कृतविद्यायाः उत्तराधिकारिणः भवेम। स्वकीयजीवने अग्रेपि संस्कृतं संस्कृतिं च अग्रे नेष्यामः इत्येतावदेव विनिवेद्य विरमामि। नमो नमः।